नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 20 पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 10 श्लोकान् पठामि। गरुडापातविश्लिष्ट मेघनादास्त्रबन्धनः दाशरथ्योः क्षणक्लेशः स्वप्नवृत्त इवाभवत्। ततो बिभेदपौलस्त्यः शक्त्या वक्षसि लक्ष्मणम् रामस्त्वनाहतोऽप्यासीद् विदीर्णहृदयः शुचा समारुतिसमानीत महौषधिहतव्यथः लङ्कास्त्रीणां पुनश्चक्रे विलापाचार्यकं शरैः सनादं मेघनादस्य धनुश्चेन्द्रायुधप्रभम् मेघस्येव शरत्कालो न किञ्चित् पर्यशेषयत् कुम्भकर्णः कपीन्द्रेण तुल्यावस्थः स्वसुकृतः रुरोध रामं शृङ्गीव टङ्कच्छिन्नमनःशिलः अकाले बोधितो भ्रात्रा प्रियस्वप्नो वृथा भवान् रामेषुभिरितीवासौ दीर्घनिद्रां प्रवेशितः इतराण्यपि रक्षांसि पेतुर्वानरकोटिषु रजांसि समरोत्थानि तच्छोणितनदीष्विव निर्ययावथ पौलस्त्यः पुनर्युद्धाय मन्दिरात् अरावणमरामं वा जगदद्येति निश्चितः रामं पदातिमालोक्यं लङ्केशं च वरूथिनम् हरियुग्यं रथं तस्मै प्रजिघाय पुरन्दरः मातलिस्तस्य माहेन्द्रम् आमुमोच तनुच्छदम् यत्रोत्पलदलक्लैब्यम् अस्त्राण्यापुः सुरद्विषाम्। एतावता मेघनादेन सर्पास्त्रस्य नागास्त्रस्य बन्धनं कृतं, परन्तु सः क्षणक्लेशः स्वप्नवृत्तः आसीत्। गरुडस्य शक्त्या तस्य बन्धनस्य तस्मिन्नेव क्षणे नाशः जातः इति कथाभागः अस्माभिः अधीतः अस्ति। इदानीम् अग्रे सरामः। रघुवंशस्य 12 सर्गस्य 77तमः श्लोकः। ततो बिभेद पौलस्त्यः शक्त्या वक्षसि लक्ष्मणम् रामस्त्वनाहतोऽप्यासीद् विदीर्ण हृदय शुचा। बहु सरलः श्लोकः, परन्तु अत्र एकः असङ्गतिः इत्याख्यः अलङ्कारः प्रयुक्तः अस्ति। अत्र रावणेन मुक्ता एका शक्तिः रामस्य तथा लक्ष्मणस्य किञ्चित् कालं यावत् चेतनां हरति। Both of them become unconscious iti ashayah asti. So this is the story where both Rama and Lakshmana become unconscious, and then Hanumana brings the Dronagiri mountain and uses the Sanjeevini from that mountain and brings back their consciousness. पदच्छेदं पश्यामः। ततः बिभेद पौलस्त्यः शक्त्या वक्षसि लक्ष्मणं रामः तु अनाहतः अपि आसीत् विदीर्णहृदयः शुचा। श्लोकः सरलः अस्ति। प्रथमं वाक्यम् एकं वाक्यमेव एकस्मिन् समये स्वीकरोमि। प्रथमायां पङ्क्तौ विद्यमानमिदं वाक्यं ततः पौलस्त्यः लक्ष्मणं शक्त्या वक्षसि बिभेद। केवलं प्रथमायाः पङ्क्तेः शब्दानां पुनारचनां कृत्वा इदं वाक्यं जायते। ततः इत्युक्ते अनन्तरं, पौलस्त्यः इत्युक्ते रावणः लक्ष्मणं सौमित्रीं शक्त्या अ स्पेसिफिक् टैप् ऑफ अस्त्र और वेपन् कासु इति तस्य आयुधस्य नाम कासु सामर्थ्ययोः शक्ति इति अमरकोशे निर्देशः अस्ति। सो शक्ति is a name of a particular weapon that's also called kasu. So kasu इत्याख्येन आयुधेन वक्षसि इत्युक्ते हृदये बिभेद भेदं कृतवान्, सः अभिनत्, सः विदारितवान् इति आशयः। अतः अनन्तरम् इत्युक्ते इन्द्रजिता नागास्त्रं क्षिप्तम् आसीत्, तस्मात् नागास्त्रात् रामलक्ष्मणौ मुक्तौ अभवताम्
इति सर्वं दृष्ट्वा अनन्तरं रावणः कासु इत्याख्यम् अस्त्रं लक्ष्मणस्य हृदयं प्रति अप्रेषयत्। लक्ष्मणस्य हृदये अनेन अस्त्रेण सह प्रहारं कृतवान्। अनेन लक्ष्मणः मूर्छितः अभवत्। इत्युक्ते रामं प्रति इदम् अस्त्रं प्रेषितं नासीत्, केवलं लक्ष्मणं प्रति एव प्रेषितम् आसीत्। लक्ष्मणः एतत् अस्त्रं प्राप्य मूर्छितः अभवत्। किञ्चित् कालं यावत् तस्य चेतना अपहृता अभवत्। अनेन अस्त्रेण सः मूर्छितः जातः। इदं सर्वं दृष्ट्वा इदानीं द्वितीयायां पङ्क्तौ उच्यते रामः अपि तादृशः अचेतनः जातः इति। रामः तु अनाहतः अपि शुचा विदीर्णहृदयः आसीत्। रामः इत्युक्ते दाशरथिः अनाहतः, न आहतः, न ताडितः, अस्त्रेण रामस्य उपरि प्रहारः न जातः, केवलं लक्ष्मणस्य उपरि प्रहारः जातः। अतः रामः अनाहतः आसीत्, तथापि सः शुचा दुःखेन, शुच इति चकारान्त स्त्रीलिङ्गशब्दः पूर्वस्मिन्नपि एकस्मिन् श्लोके अस्माभिः दृष्टः। शुचा इत्युक्ते दुःखेन, दुःखेन रामः कीदृशः अभवत्? विदीर्णहृदयः इत्युक्ते यस्य हृदयं विदीर्णं जातं, यस्य हृदयं भिन्नं भग्नं जातं, यस्य मनः भग्नम् अभवत्। रामस्य हृदये साक्षात् आघातः न कृतः आसीत्, तथापि लक्ष्मणस्य अवस्थां दृष्ट्वा बन्धुप्रेम्णा रामस्य हृदयम् अपि लाक्षणिकार्थेन, लक्ष्मणस्य हृदयं तु प्रत्यक्षं भग्नम् अभवत्, रामस्य हृदयं लाक्षणिकार्थेन भग्नम् अभवत्, परन्तु दृश्यम् उभयोः विषये समानमेव आसीत्। लक्ष्मणः बाणस्य शक्त्याः आघातेन मूर्छितः जातः। एतत् सर्वं दृष्ट्वा विदीर्णहृदयः रामः अपि मूर्छितः जातः। अनेन प्रकारेण द्वौ अपि रामलक्ष्मणौ स्वस्य स्वस्य चेतने किञ्चित् समयं यावत् त्यक्तवन्तौ इति आशयः। अत्र विशेषः कश्चन साहित्यस्य बिन्दुः मया वक्तव्यः। अयम् अत्र असङ्गतिः अलङ्कारः अस्ति। असङ्गतिः अलङ्कारः इत्यस्य कः अर्थः? कार्यम् एकस्मिन् स्थले भवति, परन्तु कारणम् अन्यत्र विद्यते। अस्य अलङ्कारस्य असङ्गतिः अलङ्कारः इति नाम दीयते। तत्र कुवलयानन्दे इत्युक्ते अलङ्कारस्य ग्रन्थे कानिचन अन्यानि अपि उदाहरणानि अस्य अलङ्कारस्य दत्तानि सन्ति, परन्तु अत्र विद्यमानं रघुवंशे विद्यमानम् इदम् उदाहरणं रावणेन लक्ष्मणस्य उपरि बाणः क्षिप्तः आसीत्। इत्युक्ते कारणं लक्ष्मणे आसीत्। लक्ष्मणस्य हृदयं तु भग्नम् अवश्यं जातं, परन्तु सः विषयः नास्ति। रामस्य अपि हृदयं भग्नं जातं। केन कारणेन भग्नं जातं? रावणेन त्यक्तेन बाणेन रामस्य हृदयं भग्नं जातम्। अनेन प्रकारेण कारणम् इत्युक्ते बाणः एकस्मिन् स्थले इत्युक्ते लक्ष्मणे, परन्तु कार्यम् इत्युक्ते चेतनानाशः अपरस्मिन् स्थले इत्युक्ते रामे। अनेन प्रकारेण एकस्मिन् स्थले कार्यम्, अपरस्मिन् स्थले कारणम् इति असङ्गतिः अलङ्कारः अस्ति। एतत् असङ्गतिः अलङ्कारस्य अत्र अस्मिन् 12 सर्गे दृष्टम् उदाहरणं वर्तते। अन्वयं पश्यामः। ततः पौलस्त्यः शक्त्या लक्ष्मणं वक्षसि बिभेद, रामः तु अनाहतः अपि शुचा विदीर्णहृदयः आसीत्। अर्थः, अनन्तरं रावणः कासु शक्त्या लक्ष्मणस्य हृदयं विव्याध, तद् दृष्ट्वा रामस्य हृदयं साक्षात् प्रहारं विना अपि शोकेन विदीर्णम् अजायत। रावणः शक्तिं प्रयुज्य लक्ष्मणं उरसि बिभेद, लक्ष्मणः भूतले अपतत्। तत् शोकेन रामः आहतः अपि तत्पार्श्वे अपतत्। तस्य हृदयं शोकेन विदीर्णम् आसीत्। रावणः युगपद् एव द्वौ अपि अपार्तयत् इति पुस्तकस्थः अर्थः। रघुवंशस्य 12 सर्गस्य 870तमः श्लोकः। समारुतिसमानीत महौषधिहतव्यथः, लङ्कास्त्रीणां पुनश्चक्रे विलापाचार्यकं शरैः। इदानीं मारुतिना औषधिः आनीता, तया औषध्या
सः लक्ष्मणः पुनः चेतनां प्राप्य राक्षसान् अहन् इति अत्र आशयः अस्ति. The way Kalidasa puts it is in a very beautiful manner. Let's see. अत्र पदच्छेदः सः मारुतिसमानीत महौषधि हतव्यथः लङ्कास्त्रीणां पुनः चक्रे विलाप आचार्यकं शरैः. This word Vilapacharyakam is very beautiful. Let's see that, but before that, let's have the remaining part of the shloka. Chakre iti kriyapadam akarot iti arthaha kru dhatoh lit lakarasya prathama purusha ekvachanasya rupamasti. By now we have seen enough lit lakara forms. So by looking at the lit lakara forms, I think you should be able to understand where it lies. Usually it is either prathama purusha ekvachanam, dvivachanam or bahuvachanam. So kaha chakre saha. Saha ityukte lakshmanah. रामः लक्ष्मणः द्वौ अपि चेतने त्यक्तवन्तौ इति अस्माभिः पूर्वं दृष्टम्. इदानीं द्वयोः अपि चेतना पुनः प्राप्ता. ताभ्यां लक्ष्मणस्य विषये अत्र अस्मिन् श्लोके वर्णनं कृतमस्ति. अतः कः चक्रे सः इत्युक्ते लक्ष्मणः. सः पुनः चक्रे पुनः प्रारम्भे अपि सः राक्षसान् अहनन्, परन्तु तदनन्तरं किञ्चित् कालं यावत् सः चेतनाहीनः जातः आसीत्. इदानीं चेतनां सम्प्राप्य पुनः अप्रथमवारं पुनः पुनः अनेकवारं सः राक्षसान् अहन् इति आशयः. राक्षसान् अहन् इति अग्रे आगमिष्यति, केवलम् आशयः मया अत्र उक्तः. अतः सः पुनः चक्रे. कीदृशः सः? इदानीं पूर्वस्मिन् श्लोके तु अस्माभिः दृष्टं तस्य चेतना नष्टा जाता आसीत्. इदानीं तस्य चेतना पुनः प्राप्ता इति तस्यैव विशेषणरूपेण यः शब्दः प्रयुक्तः अस्ति तेन ज्ञाप्यते. अतः कीदृशः सः? मारुति समानीत महौषधि हतव्यथः. सरलः समासः. मारुति समानीत. मारुतीना समानीत. मारुतिः इत्युक्ते हनुमान्, समानीत इत्युक्ते सम्यक् आनीतम्. मारुतिना समानीता. का समानीता? महौषधिः. महती औषधिः महौषधिः. महत् शब्दस्य समासे नित्यं महा इति आदेशः भवति. अतः महा प्लस औषधिः महौषधिः. अतः मारुति समानीत महौषधिः. मारुति समानीता इत्युक्ते मारुतिना समानीता महौषधिः. The great medicine brought by Maruti. अनया औषध्या किम अभवत्? हता इत्युक्ते नष्टा. मारुति समानीत महौषध्या हता. मारुति समानीत महौषधि हता. या औषधिः मारुतिना आनीता तया हता नष्टा गता. किम नष्टा? व्यथा बाधा पीडा. अतः तया औषध्या बाधा पीडा नष्टा आसीत्. एतत् सर्वम् अन्ते बहुव्रीहि समासेन एकत्र रूपेण स्थाप्यते. मारुति समानीत महौषधि हता व्यथा यस्य सः. The one whose pida, the one whose danger was removed because of the medicine brought by Hanuman. अतः मारुति समानीत महौषधि हता व्यथा यस्य सः. मारुति समानीत महौषधि हतव्यथः. बहुव्रीहि समासः अस्ति. बहुव्रीहि समासे पुंवद् भावः अपि भवति. So understand this. Purvapada is in the strilinga. Maruti samanita mahaushadhi hata. That hata becomes hata. This is not normal. For example, Sitayaha patihi. You still say Sita patihi. You don't say Sita patihi. That Purvapada doesn't become pullinga. Only two samasas this particular Purvapada becomes pullinga. One is Karmadharaya. Dirgha rajjuhu iti dirgha rajjuhu. It becomes pullinga. And second is Bahuvrihi. So Maruti samanita mahaushadhi hata vyatha yasya saha. मारुति समानित महौषधि हतव्यथः इति बहुव्रीहि समासे पुंवद्भावः भवति. मारुतिना या औषधिः आनीता तया यस्य पीडा नष्टा जाता तादृशः लक्ष्मणः.
अतः कथाभागः कः? रावणेन कासु शक्त्या लक्ष्मणः मूर्छितः कृतः आसीत्। तदनन्तरं मारुतिः सञ्जीविनी औषधियुक्तं द्रोणगिरिपर्वतम् आनीतवान्। तत्र स्थायाः औषध्याः साहाय्येन लक्ष्मणः पुनः स्वस्थः अभूत् इति सर्वं कथाभागः। एतादृशः लक्ष्मणः, so all this goes as a विशेषण, मारुति समानीत महौषधि हतव्यथः सः, and what does he do? पुनः चक्रे, once again he killed all the rakshasas, so पुनः चक्रे इति आशयः। इदानीं चक्रे इत्यस्य कर्मपदम् इत्युक्ते किं चक्रे, what did he do? मया पुनः पुनः इदमुच्यमानमस्ति राक्षसान् हतवान् इत्यादिकं, परन्तु तादृशः निर्देशः अत्र श्लोकेन विद्यते. So same thing has been very beautifully and subtly put in by Kalidasa over here. Ayam Lakshmanaha Punaha Kim Chakre. Ayam Lakshmanaha Punaha Vilapacharyakam Chakre. In the simplest language, Vilapacharyakam means Pathanam, teaching. So Lakshmana did the teaching. Lakshmanaha Pathanam akarot. इति अत्र व्याकरणरूपेण अर्थः अस्ति. व्याकरणरूपेण in the sense चक्रे इत्यस्य कर्मपदं किं? पाठनम् इत्यर्थे. So लक्ष्मणः पाठनं चक्रे इति अत्र सामान्यः अर्थः वर्तते. But now let's see what that Pathana has to do with Vilapacharyakam. We start with the word Vilapacharyaha. Vilapacharyaha ityukte Vilapasya Acharyaha. So just like the way you have Vyakranasya Acharyaha, Sahityasya Acharyaha, Nyayasya Acharyaha, in the same way Vilapasya Acharyaha ityukte Saha Acharyaha yaha Vilapaha katham karaniyaha iti pathayati. What is Vilapa? Vilapa ityukte krandanam, dukkham, paridevanam and so on. So Vilapacharyaha iti saha acharyaha yaha Vilapaha katham karaniyaha iti pathayati. यथा व्याकरणाचार्यः व्याकरणं पाठयति तथैव विलापाचार्यः विलापः कथं करणीयः इति पाठयति. सः विलापाचार्यः, and there is a k letter in front of it, that k is added for tasya karma. So विलापाचार्यस्य कर्म इत्युक्ते विलापाचार्यः कः? सः यः विलापः कथं करणीयः इति पाठयति. तस्य कर्म किं? विलापः कथं करणीयः इति पाठनं. So teaching how to do the dukkha is his karma. So that karma is defined by the word vilapacharyakam ityukte pathanam. So vilapacharyasya karma विलापः कथं करणीयः इति पाठनम् इति उपदेशनम् इति अत्र विलापाचार्यकम् इति शब्दस्य अर्थः अस्ति. So this is a new word, new pratyaya. So I have given some Vyakarana notes also, not required for your exam. If you're interested, you can take a look at it separately. So atra ashayah kaha Lakshmanaha vilapacharyakam chakre ityukte Lakshmanaha vilapaha katham karaniyaha iti pathitavan. And how are we doing the vigraha of vilapacharyakam? Vilapasya acharyaha vilapacharyaha. So that's Shashti Tatpurusha. And Vilapacharyasya karma. So that's a Tadhita Vritti. Vilapacharyasya karma ityasmin arthe Vilapacharya shabdat Tadhita samnyakaha ka iti pratyayaha bhavati. Ak to be technically correct, but doesn't matter for now. Ante Vilapacharya ka iti shabdaha siddhyati. Anena prakareण अत्र विग्रहः क्रियते. अनेन प्रकारेण अत्र लक्ष्मणः यः पुनः चेतनां प्राप्तवान् तादृशः लक्ष्मणः विलापाचार्यकं कृतवान् इत्युक्ते सः विलापविषयस्य पाठनं कृतवान्. केषां कृते पाठनं कृतवान्? लङ्कास्त्रीणां कृते. लङ्कास्त्रीणां, लङ्कायाः नारीणां, राक्षसपत्नीनां. So because all the Rakshasas were killed, their wives started crying, and it was appearing as if Lakshmana is teaching them how to cry. In other words, Lakshmana kills one Rakshasa, somebody else starts crying. Kills another Rakshasa, somebody else starts crying.
and so on. So Lakshmana was actually guiding them on the path of crying. अतः लक्ष्मणः विलापाचार्यकम् इत्युक्ते विलापस्य पाठनं करोति इति आशयः. अतः लङ्कास्त्रीणां सः पाठनं चक्रे. केन पाठनं चक्रे? कस्य साहाय्येन पाठनं चक्रे? शरैः, बाणैः. स्वस्य बाणैः राक्षसान् हत्वा विलापः कथं करणीयः इत्यस्य किल पाठनम् एव सः राक्षसपत्नीभ्यः दत्तवान्. लक्ष्मणः स्वस्य बाणैः राक्षसान् अहन्. स्वपतीन् मृतान् दृष्ट्वा राक्षसपत्न्यः उच्चैः आक्रोशं प्रारभन्त. अतः लक्ष्मणेन एव ताः इत्युक्ते राक्षसपत्न्यः आक्रोशस्य पाठाः पाठिताः इत्येव दृश्यते स्म इति अत्र आशयः अस्ति. So this Vilapacharyaka word is very beautiful, quite loaded, and that makes this otherwise a simple shloka a little bit difficult to comprehend. अन्वयं पश्यामः. मारुति समानीत महौषधि हतव्यथः सः शरैः लङ्कास्त्रीणां पुनः विलापाचार्यकं चक्रे. हनुमता आनीतया औषध्याः प्रभावेण यस्य पीडा नष्टा जाता तादृशः लक्ष्मणः पुनरेकवारं राक्षसपत्नीभ्यः विलापः कथं करणीयः इति अध्यापयामास. लक्ष्मणः हनुमता आनीतया सञ्जीविन्या औषध्या अपगतव्यथः सन् लङ्कास्त्रीणां विलापाय पुनः युद्धसन्नद्धः अभवत्. लङ्कास्त्रीणां रोदनं युद्धे लक्ष्मणेन हनिष्यमाणानां मरणेन. They were crying because Lakshmana killed somebody इति अत्र भावः. रघुवंशस्य 12 सर्गस्य 69तमः श्लोकः. सनादं मेघनादस्य धनुश्चेन्द्रायुधप्रभं मेघस्येव शरत्कालो न किञ्चित् पर्यशेषयत्. इदानीं लक्ष्मणस्य तथा च मेघनादस्य युद्धं जातम् इति अत्र वर्णनमस्ति. So throughout many of the previous verses we have been looking at utpreksha as an alankara again and again, but that eva word which is seen used for utpreksha is actually also used for upama, and now you can see an upama alankara in this particular shloka. पश्यामः. सः नादं मेघनादस्य धनुः च इन्द्रायुधप्रभं मेघस्य इव शरत्कालः न किञ्चित् पर्यशेषयत्. किं वाक्यं? सः न किञ्चित् पर्यशेषयत्. सः इत्युक्ते लक्ष्मणः किञ्चित् किमपि. अत्र चित् इति प्रत्ययः नास्ति, इदं स्मर्तव्यं. There is no chit pratyaya in Sanskrit grammar. I mean, you can say chit as a pratyaya purely for convenience, and in most of your Gita Sopanam, Gita Pravesha books, chit is taught as a pratyaya. But in the reference, in the frame of Ashtadhyayi, there is no pratyaya called chita, there is no pratyaya called chana. They are just avyayas. So kima and chita are two different avyayas. You combine them together, just like iti and eva you combine to say ityeva. In the same way, kim and chita you combine to form kinchita. अर्थः सः एव अस्ति, किमपि इति. सः किञ्चित् न पर्यशेषयत्. पर्यशेषयत् इत्यत्र शिश इति धातुः अस्ति. तस्य णिच् प्रत्ययान्तस्य लङ्लकारस्य प्रथमपुरुषैकवचनं. सो परि प्लस अशेषयत्. शेषयति इत्युक्ते उर्वरितं स्थापयति. Saves or retains something, does not use it, or whatever is the action, destroy it fully. So atra saha ityukte Lakshmanaha na kinchit paryasheshayat. He did not save anything, he did not retain anything. Lakshmanaha kimapi avashishtam na sthapitavan, Lakshmanaha sarvasya nasham krutavan iti ashayah. कस्य संदर्भेण? सः कस्य न किंचित् पर्यशेषयत्? मेघनादस्य. अत्र शब्दः अस्ति
इन्द्रजितः रावणपुत्रस्य मेघनादस्य किंचित इत्युक्ते whatever was there on the battlefield न किंचित पर्यशेषयत्. लक्ष्मणः मेघनादस्य न किंचित पर्यशेषयत्. मेघनादः इत्युक्ते रावणपुत्रः इन्द्रजित् मेघं नादयति सः मेघनादः. नो चेत् मेघस्य नादः इव नादः यस्य सः मेघनादः. अस्य मेघनादस्य लक्ष्मणः न किमपि अशेषयत्, सर्वस्य नाशं कृतवान् इति अर्थः. इदानीं किमपि न अशेषयत् इत्युक्ते विशेषेण कस्य कस्य नाशः तेन कृतः इति चेत् नादम् इन्द्रायुधप्रभं धनुः. सः इत्युक्ते लक्ष्मणः मेघनादस्य किं किं न पर्यशेषयत्. So what all things on that battlefield he destroyed? Nadam तथा च इंद्रायुधप्रभं धनुः. So that's over there in the shloka. Saha मेघनादस्य नादम धनुः च इंद्रायुधप्रभं न किंचित पर्यशेषयत्. Nadam ityukte garjanam, shabdam. So he attacked Meghanada in such a way that Meghanada's voice was completely suppressed because of that. Itopi kim Indrayudha prabham dhanuhu. Dhanuhu ityukte bo Indrayudha prabham. Indrasya dhanushah ya kantihi तादृशी एव कान्तिः यस्य विद्यते तादृशं धनुः इंद्रायुध प्रभं धनुः. So his bow had the same kind of power or same kind of kanti, same kind of glow as that of Indra. प्रतिपदार्थं पश्यामः. इन्द्रः इत्युक्ते देवराजः, आयुधम् इत्युक्ते शस्त्रम्, इन्द्रस्य आयुधम् इत्युक्ते इन्द्रायुधम् इत्युक्ते इन्द्रस्य धनुः. इन्द्रायुधस्य प्रभा इव प्रभा अस्य इति इन्द्रायुधप्रभं धनुः इदं मेघनादस्य धनुः. प्रभा इत्युक्ते कान्तिः, धनुः इत्युक्ते शरासनं चापः. अतः मेघनादस्य धनुषः कान्तिः इन्द्रस्य धनुषः सदृशी आसीत्. तं धनुः अपि लक्ष्मणः अभञ्जयत्. अनेन प्रकारेण तस्मिन् युद्धे तस्मिन् रणे लक्ष्मणः मेघनादस्य प्रथमं तु नादम् अभञ्जयत्, नादं नाशितवान्. अपरं तु तस्य धनुः यस्य कान्तिः इन्द्रस्य धनुसदृशी आसीत् तत् धनुः अपि सः अभञ्जयत् इति कथाभागः अस्ति. इदानीं शब्दद्वयमपि अत्र अवशिष्टं. मेघस्य इव शरत्कालः. वेरी ब्यूटिफुल उपमा गिवन बाय कालिदास. लक्ष्मणः मेघनादस्य नादं तथा च मेघनादस्य धनुः कथम् अभञ्जयत्? शरत्कालः मेघस्य इव. This requires a little bit of explanation. So Sharatkala means Sharad Rutu. Sharad Rutu usually comes in the month of September, October. It comes after the Varsha Rutu, or more particularly, it comes after Shravana, Bhadrapada, and so on. So before this Sharad Rutu, during the end period of the Varsha Rutu, the Varsha is slightly low in volume. It is mixed with the sunlight. So basically, there is a lot of loud noise of the clouds, but there is a little Varsha. And because there is a sunlight intermixed with Varsha, you can see the Indradhanu in the sky. So just before the Sharad Rutu starts, that is the Hasta Nakshatra to be precise, just before this Hasta Nakshatra starts somewhere in the October, you can hear the nada of the clouds, the meghas, and you can also see the Indradhanu, the rainbow in the sky. And now comes the Sharad Rutu. In the Hasta Nakshatra, once again there is an extreme voluminous Varsha. So Tivra Varsha Tatra Vartate. That Varsha, the sound of that Varsha is so high that it just suppresses the sounds of the Megha, and there is no more sun, so it completely kills off or vanishes the Indradhanu, the rainbow appearing in the sky. Look at the Upama. शरत्काले हस्तनक्षत्रे तीव्रा वर्षा भवति. अस्याः वर्षायाः घोरेण, घोरेण इत्युक्ते तीव्रेण, घोरेण नादेन
मेघगर्जनायाः नादः अपि न श्रोतुं शक्यते। तथैव सूर्यप्रकाशस्य अभावेन आकाशे इन्द्रधनुः अपि न दृश्यते। इत्युक्ते शरद ऋतुः, now this is Kalidasa's प्रतिभा, शरद ऋतुः मेघनादं नाशयति, इन्द्रधनुः नाशयति, तथैव लक्ष्मणः अपि शरवर्षणेन मेघनादस्य नादम् इन्द्रधनुषः सदृशं तस्य धनुः अपि ननाश. So the Vyakyanas say this, यथा शरत्कालः मेघस्य शक्रचापसदृशं चापं, शक्रचाप इंद्रधनु, शक्रचापसदृशं चापं गर्जितं च निःशेषीकरोति, तथैव लक्ष्मणेन अपि कृतम्. So this is a classic upama alankara. What is the upameya? Lakshmanasya sharavarshanam, the one for which somebody's upama is given. So Lakshmanasya sharavarshanam is the upameya. Who is the upamana? Sharadrutoho varshanam iti upamana. Samana dharmaha nadabhangaha noche dhanurbhangaha iti samana dharmaha. उपमावाचक शब्दः इव, मेघस्य इव. अनेन प्रकारेण यथा शरदृतौ मेघस्य नादस्य नाशः इन्द्रधनुषः नाशः, तथैव लक्ष्मणेन तत्र युद्धे मेघनादस्य नादस्य नाशः तथा च इन्द्रधनुसदृशं विद्यमानं मेघनादस्य यद् धनुः तस्यापि नाशः कृतः. Very beautiful upama is over here. अन्वयः सः मेघनादस्य नादम् इन्द्रायुधप्रभं धनुः च शरत्कालः मेघस्य इव न किञ्चित् पर्यशेषयत्. यथा शरदृतुः मेघानां नादम् इन्द्रधनुः च निःशेषीकरोति, तथैव लक्ष्मणः अपि मेघनादस्य ध्वनिं तथा च इन्द्रधनुस्सदृशी प्रभा यस्य अस्ति तादृशं च तस्य धनुः व्यनाशयत्. पुस्तके दत्तः अर्थः, शरत्काले वर्षासूचकानि गर्जितेन्द्रधनुरादीनि न भवन्ति, तदा मेघः न गर्जति न वा इन्द्रधनुः प्रदर्श वर्षति. लक्ष्मणः मेघनादापरनामधेयम् इन्द्रजितं नीरवम, रव इत्युक्ते साउंड, नीरवम विदाउट एनी साउंड, नीरवम निरसतया इति भावः, निरस्त्रं निर्जीवं च अकरोत् इति आशयः. रघुवंशस्य 12 सर्गस्य 80तमः श्लोकः. कुम्भकर्णः कपीन्द्रेण तुल्यावस्थः स्वसुः कृतः रुरोधरामं शृङ्गीव टङ्कच्छिन्नमनःशिलः. इदानीम् इन्द्रजितः वधः जातः, अनन्तरं कुम्भकर्णः रामेण सह युद्धाय प्राविशत् इति अत्र अस्य श्लोकस्य आशयः अस्ति. कुम्भकर्णः कपीन्द्रेण तुल्य अवस्थः स्वसुः कृतः रुरोध रामं शृङ्गीव टङ्क छिन्न मनःशिलः. पश्यामः किं क्रियापदं रुरोध, रोधयामास, रोधनम् अकरोत्, विरोधं कृतवान् इति अर्थः. कः रुरोध? कुम्भकर्णः. इदानीं कुम्भकर्णस्य अत्र युद्धे प्रवेशः जातः. रावणस्य अनुजः कुम्भकर्णः, कुम्भः इव कर्णौ अस्य सः इति शब्दस्य व्युत्पत्तिः अस्ति. कुम्भकर्णस्य कर्णौ तादृशौ आस्तां वा न इति अत्र न प्रश्नः, शब्दस्य एतादृशी व्युत्पत्तिः दीयते. अयं कुम्भकर्णः रुरोध इत्युक्ते रोधयामास. कं रुरोध? रामं रुरोध, रामस्य सह विरोधं कृतवान् इति आशयः. कीदृशः कुम्भकर्णः? कुम्भकर्णस्य विशेषणं किं दत्तमस्ति? कपीन्द्रेण स्वसुः तुल्यावस्थः कृतः. स्वसृ इत्युक्ते भगिनी, कुम्भकर्णस्य भगिनी शूर्पणखा. शूर्पणखायाः अवस्था कीदृशी आसीत्? तस्याः नासिका, तस्याः कर्णः च छिन्नः जातः. तथैव कुम्भकर्णस्य अपि अभवत्. So before it came for fighting with Rama,
Kapindra, that is Kapinam Indraha, Vanarāṇām Raja, Sugrivaha, Kim Krutavan, Swasuhu, Ityukte Bhaginyaha Tulyavastha. Tulyavastha, Tulya Avastha Yasya Saha. Tulya ityukte samana, Avastha ityukte sthitihi, Ataha Swasuhu Tulya Avastha. शूर्पणखायाः नासिका कर्णः च लक्ष्मणेन कृतः आसीत् तादृशीम् एव अवस्थाम् इत्युक्ते तुल्याम् अवस्थां कपीन्द्रः इत्युक्ते सुग्रीवः कुम्भकर्णं प्रेषितवान् आसीत् इत्युक्ते कपीन्द्रः इत्युक्ते सुग्रीवः कुम्भकर्णस्य अपि तादृशीम् एव अवस्थां कृतवान् आसीत् इति अत्र कुम्भकर्णस्य वर्णनं दीयते। कुम्भकर्णः स्वसुः तुल्यावस्थः कृतः। अत्र तुल्यावस्थः इति असमर्थसमासः अस्ति। किमर्थम्? Understand, now you should be able to realize this on your own. Swasuh tulyavastha. So only one component of the samasa, tulya, has an anvaya with swasu. Swasuh tulya, swasrutulya, and swasrutulya avastha yasya saha swasrutulyavastha इति अत्र वक्तव्यम्। परन्तु अत्र केवलं तुल्या इति शब्दस्य अवस्था इत्यनेन अत्र समासः कृतः अस्ति। स्वसुः इत्यस्य तत्र अन्वयः न संभवति, अतः अत्र तुल्यावस्था इति असमर्थसमासः। वेरी सिमिलर एग्जांपल इज गुरुकुलम। रामस्य गुरुकुलम इज असमर्थ, रामस्य गुरोः कुलम इति वक्तव्यम्। सिमिलरली स्वसुः तुल्या अवस्था इति वक्तव्यम्, परन्तु स्वसुः तुल्यावस्थः इति अत्र समासः कृतः अस्ति। एनिवे सः व्याकरणांशः। अत्र श्लोकस्य आशयः कः इति चेत् सुग्रीवेण नासाकर्णकृता अवस्था यस्य कृता सः कुम्भकर्णः रामं रुरोध, सः रामस्य रोधनं कृतवान्। Once again we have an utpreksha over here. कुम्भकर्णेन कृतम् इदं रोधनं कथं दृश्यते स्म? टङ्कच्छिन्न मनःशिलः शृङ्गी इव. Understand this point. There is a huge mountain. This mountain is called a Manashila. Why is it called Manashila? Because Manashilaha ityakhya kashana raktavarnasya dhatuhu asti. There is a red colored metal called Manashila, metal or some naturally occurring element, and the mountain is full of that metal. So the mountain also in general appears reddish, परंतु तत्र तस्य उपरि वालुः अस्ति, मृत्तिका वर्तते, वृक्षाः वर्तन्ते. So in general you will not be able to see that particular mountain as red. But if some part of that mountain is cleared off, so you remove all the sand, you remove the trees, you remove whatever vegetation is there and so on, and if you make it completely barren because of the underlying red colored stone, that part of the mountain will start appearing red. This is what the Kumbhakarna was looking like. So Kumbhakarna obviously is pretty huge as compared to Rama, Lakshmana or other Vanaras. So Kumbhakarna has been imagined that he is as if that Parvata, and some part of that Parvata has been cut off in the sense the vegetation and other stuff has been cut off, and the underlying red colored stone is visible, which is compared to the fact that Sugriva had cut the Nasika and the Karna of Kumbhakarna, and underlying blood was visible on Kumbhakarna. So that's the Utpreksha that Kalidasa has put in. Let's see this word by word. Tanka chinna manashilaha shrungi iva. Shrungi ityukte parvataha. Shrungam asya asti iti shrungi. Tanka iti vishishtam shastram. So the weapon used to cut a mountain or cut a stone is called tanka. Shila bhedana shastram. Parashu sadrusham tikshanam ayudham yat parvatasya bhedanartham prayujyate. An axe-like weapon with sharp edges used for breaking down a mountain. So tankaha pashana dharanaha. Dharana ityukte the one who breaks. पाषाणं धारयति सः पाषाणधारणः टङ्कः इति अमरकोशे निर्देशः वर्तते.
सो टंक छिन्न, छिन्न इत्युक्ते कृत्तः, भिन्नः, डिस्ट्रॉयड, टंकेन छिन्नः, टंकेन छिन्नः, टंकस्य साहाय्येन, with that particular weapon, a part of that parvata is being torn off. So टंकेन छिन्नः मनःशीलः, मनःशील इति रक्तवर्णस्य कश्चन धातुः अस्ति, अस्य व्युत्पत्तिः कथं, मनः शीलति, मनः इत्युक्ते मानसं, शीलति इत्युक्ते आकर्षति, सः रक्तवर्णीयः धातुः, it can be red stone or red metal or an ore, something like that, यः स्वस्य रूपेण मनः आकर्षति, मनः शीलति इति मनःशीलः. So I'll take a minute over here and explain a small grammar aspect, again not required for your exam but something you should remember. टेक्निकली व्याकरणदृष्ट्या अत्र मनसः शीलः मनःशीलः इति विग्रहः अस्ति. So what we have written is manah shilati, the one who attracts the mind. There is nothing wrong in that kind of explanatory statement. Parantu vyakarana rupena manasah shilah iti vigraha asti. A simple example is Gangadharaha. What is Gangadharaha? One is tempted to say Gangam dharati or Gangam dharayati saha Gangadharaha. In general language, it is good. It is not an issue. But व्याकरण रूपेण गंगायाः धरः गंगाधरः इति तत्र व्युत्पत्तिः अस्ति. किमर्थं तत्र विशेषः प्रत्ययः अस्ति, विशिष्टं कारणमस्ति, तत् सर्वं त्यजामः. अत्र व्याकरणदृष्ट्या मनसः शीलः इति विग्रहः, परन्तु अर्थसौलभ्यार्थं, for ease of understanding, and because we are not studying grammar over here, specifically for this particular exam, it's perfectly okay to say मनः शीलति, सः मनःशीलः इति रक्तवर्णीयः धातुः. यस्मिन् पर्वते अयं मनःशीलः धातुः प्राचुर्येण वर्तते, सः पर्वतः अपि मनःशीलः पर्वतः. So that मनःशीलः शृंगी इत्युक्ते पर्वतः, what is the state in which it is there? टङ्कच्छिन्नः, टङ्कच्छिन्नः च असौ मनःशीलः, सः मनःशीलपर्वतः यस्य कश्चन अंशः टङ्कघातेन छिन्नः जातः, अतः तस्मिन् अंशे अधः विद्यमानाः रक्तवर्णीयाः प्रस्तराः स्पष्टं दृश्यन्ते. कस्मिंश्चित् स्थले मनःशीलपर्वतः टङ्केन छिन्नः भवति चेत् यथा तस्मिन् स्थले रक्तवर्णः दृश्यते, तथैव पर्वतसदृशः कुम्भकर्णः नासिकाकर्णच्छेदनादनन्तरं रक्तवर्णीयः दृश्यते स्म. इत्युक्ते कुम्भकर्णं दृष्ट्वा मन्ये अयं टङ्कच्छिन्नमनःशीलः पर्वतः इति जनाः चिन्तयन्ति स्म, अतः अयम् उत्प्रेक्षालङ्कारः. एतादृशः कुम्भकर्णः कीदृशः? टङ्कच्छिन्नमनःशीलः इव भासमानः, कपीन्द्रेण स्वसुः तुल्यावस्थः कृतः कुम्भकर्णः शृंगी इव रामं रुरोध. How a mountain usually stops the road for the travelers, अनेनैव प्रकारेण अयं कुम्भकर्णः अपि रामस्य मार्गं रुरोध इति आशयः. पर्वताः सामान्यरूपेण मार्गम् अवरुन्धन्ति, तथैव कुम्भकर्णः अपि रामस्य मार्गम् अवरुद्धवान्, परन्तु तथा कुर्वन् सः टङ्कच्छिन्नमनःशीलपर्वतसदृशः दृश्यते स्म इति आशयः. अन्वयः: कपीन्द्रेण स्वसुः तुल्यावस्थः कृतः कुम्भकर्णः रामं टङ्कच्छिन्नमनःशीलः शृंगी इव रुरोध. सुग्रीवेण कर्णनासिकाच्छेदेन यस्य स्थितिः स्वस्य भगिन्याः शूर्पणखायाः सदृशी एव कृता आसीत्, तादृशः कुम्भकर्णः परशुना छिन्ने जाते रक्तवर्णीयाः पाषाणाः यत्र दृश्यन्ते, मन्ये तादृशं मनःशीलपर्वतसदृशः सन् रामम् अवारुधत्. पुस्तके दत्तः अर्थः: सुग्रीवः कुम्भकर्णस्य कर्णनासादिकं शूर्पणखायाः लक्ष्मणः इव चिच्छेद. एवं विरूपितः कुम्भकर्णः टङ्केन
विदारितमनश्शिलः पर्वतः इव रामं, टाइपिंग मिस्टेक, रामं निरुद्धवान् इति आशयः। रघुवंशस्य 12 सर्गस्य 81तमः श्लोकः। अकाले बोधितो भ्रात्रा प्रियस्वप्नो वृथा भवान् रामेषुभिरितीवासौ दीर्घनिद्रां प्रवेशितः। इदमपि उत्प्रेक्षायाः एकम् उदाहरणं। कुम्भकर्णः मृत्युं प्राप्तः इति आशयः अस्ति, परन्तु बहु सुन्दररूपेण कालिदासेन अत्र आशयः वर्णितः वर्तते। पश्यामः। अकाले बोधितो भ्रात्रा प्रियस्वप्नः वृथा भवान् राम इषुभिः इति इव असौ दीर्घनिद्रां प्रवेशितः। प्रवेशितः इत्युक्ते प्रवेशं कारितवान्, निजन्तमस्ति। प्र उपसर्गपूर्वकस्य विषधातोः निजन्तमस्ति। प्रविष्टः इत्युक्ते प्रवेशं कृतवान्, प्रवेशितः इत्युक्ते प्रवेशं कारितवान्, बेसिकली सेंट समवेयर इति आशयः। कः प्रवेशितः? हु वाज सेंट? असौ इत्युक्ते कुम्भकर्णः। अदस् इति सर्वनामशब्दः अस्ति। So all of us are familiar with एषः, सः, अयम्. In the same way, असौ अदस् सर्वनाम्नः पुल्लिङ्गे प्रथमैकवचनं, स्त्रीलिङ्गे अपि असौ इत्येव भवति, परन्तु अत्र अस्मिन् सन्दर्भे पुल्लिङ्गे अस्ति। अयं कुम्भकर्णः कुत्र प्रवेशितः? दीर्घनिद्रां। दीर्घा च असौ निद्रा च। दीर्घा एलोंगेटेड चिरा निद्रा। पुनरेकवारम् अत्र कर्मधारय समासः अस्ति, पुंवद्भावः भवति, दीर्घनिद्रा इति भवति। सो कुम्भकर्णः दीर्घनिद्रां चिरनिद्रां प्राप्तवान्, सः अम्रियत। केन चिरनिद्रां प्राप्तवान्? कस्य कारणेन इत्युक्ते कः तं चिरनिद्रां प्रति अप्रेषयत्? राम इषवः, रामस्य बाणाः। इषुः इत्युक्ते बाणः, रामस्य इषुः। इट इज नॉट रामेषु, इट इज रामेषुः। अ विसर्ग मेक्स अ ह्यूज डिफरेंस। सो राम इषुः, रामस्य बाणैः कुम्भकर्णः चिरनिद्रां प्रेषितः। कथम? So in what way Rama's arrows sent him to death? प्रियस्वप्नः भवान् भ्रात्रा अकाले वृथा बोधितः इति उक्त्वा इव। वेरी ब्यूटिफुल इमेजिनेशन। प्रियस्वप्नः, प्रियः स्वप्नः यस्य सः। कुम्भकर्णः सदैव निद्राति, अतः प्रियः अभिष्टम् इप्सितं। स्वप्नः इत्युक्ते निद्रा, अतः प्रियः स्वप्नः यस्य सः प्रियस्वप्नः भवान् इत्युक्ते त्वं। भवान् प्रियस्वप्नः अस्ति इति रामस्य बाणाः एज इफ कुम्भकर्णम् उक्तवन्तः। भवान् प्रियस्वप्नः अस्ति, निद्रा तव अभिष्टा अस्ति, निद्रा तुभ्यम् अतीव रोचते, तथापि भ्रात्रा इत्युक्ते रावणेन अकाले, अप्रशस्ते काले, न कालः इति अकालः, न कालः मीन्स न उचितः कालः, न प्रशस्तः कालः। You were probably dreaming in mid of some sweet sleep, and in that aprashasta kala you were woken up. Vrutha iti avyayam, mudha, vyartham, without any reason. Bodhitaha, उत्थापितः, जागरितः भवान् अस्ति। तुभ्यं निद्रा बहुप्रियः वर्तते, तथापि तव अग्रजः रावणः त्वां निद्रातः अनुचिते काले उत्थापितवान्, अतः त्वां वयं पुनः चिरनिद्रास्थं कुर्मः, we will give back you your sleep इति उक्त्वा। so as if इति उक्त्वा रामबाणाः कुम्भकर्णम् अघ्नन् इत्येव अदृश्यत। सो इति उत्प्रेक्षा अस्ति। प्रियस्वप्नः भवान् भ्राता अकाले वृथा बोधितः इति उक्त्वा इव ते इत्युक्ते बाणाः तं दीर्घनिद्रां प्रति अप्रेषयन् इति अस्य श्लोकस्य आशयः अस्ति। सो a simple thing like Rama's banas killed Kumbhakarna, but the way that has been put in the alankarika or in a form where rasa is significantly elevated, that's exactly what we say vakyam rasatmakam kavyam.
सरल रूपेण रामस्य बाणैः कुंभकर्णः मृत्युं प्राप्तवान् is a vakya, and you change it by saying अकाले बोधितो भ्राता प्रिय स्वप्नो वृथा भवान रामेषु भिरति वासो दीर्घनिद्रां प्रवेशिता. It becomes रसात्मक and therefore it becomes काव्य. अन्वयं पश्यामः. रामेषुभिः इत्युक्ते राम इषुभिः, रामस्य इषु षष्ठी तत्पुरुषः अस्ति. रामेषुभिः प्रियस्वप्नः भवान् भ्राता वृथा अकाले बोधितः इति असौ दीर्घनिद्रां प्रवेशितः. रामस्य बाणाः कुम्भकर्णं चिरनिद्राम् अप्रेषयन्. मन्ये as if रामः तुभ्यं निद्रा अतीव रोचते, तथापि रावणः त्वां निद्रातः अकाले एव उत्थापितवान्, अतः अहं तुभ्यं पुनः चिरनिद्रां ददामि इत्येव अवोचत्. सो रामः अवोचत्, नोचेत् रामस्य बाणाः अवोचन्. ईदर वे यू कैन राइट. पुस्तके दत्तः अर्थः. कुंभकर्णस्य निद्रा अतीव इष्टा, तथा भूतः असमये भ्रात्रा, टाइपिंग मिस्टेक, भ्रात्रा रावणेन बोधितः बाधितः च तस्य अभीप्सितं पूरयितुम् इव रामबाणाः दीर्घनिद्रां तं प्रापयामासुः इति पुस्तकस्थः.